practice session today of the Mangala Shlokas and the Bhumi Varga. Okay. First, I will recite the Mangala Shlokas and the entire Bhumi Varga. Then, whoever is ready to recite and practice here on the session, you raise your hands, and then I will give you a chance to chant today. So we will not be taking any questions today because Mahodaya is not there. As we posted in the group will be open on Wednesdays and Saturdays for questions. So today, please keep all your questions with you, and when Mahodaya is available, you can ask your questions or you can post it in the group. Okay. Am I audible now? Okay, I will try and speak a little bit loudly. Just a minute. अथ अमरकोशः यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रियै चामृताय च समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम् प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुंनपुंसकं ज्ञेयं तद्विशेषविधेः क्वचित् भेदाख्यानाय न द्वन्द्वो नैकशेषो न संकरः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमादृते त्रिलिङ्ग्यान् त्रिष्विति पदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिन पूर्वभाक् अथ द्वितीयकाण्डम् वर्गाः पृथ्वीपुरक्ष्माभृद् वनौषधिमृगादिभिः नृब्रह्मक्षत्रविक्षूद्रैः साङ्गोपाङ्गैरिहोदिताः अथ भूमिवर्गः भूर्भूमिरचलानन्ता रसा विश्वम्भरा स्थिरा धराधरित्री धरणिः क्षोणिर्ज्याकाश्यपीक्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौरिला कुम्भिनी क्षमा
भूतधात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादूषः क्षारमृत्तिका ऊषवानूषरो द्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वेखिला प्रहते समे त्रिष्वथो जगति लोकः विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः देशः प्राग्दक्षिणः प्राच्यः उदीच्यः पश्चिमोत्तरः प्रत्यन्तोऽम्लेच्छदेशः स्यात् मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिः मध्यं विन्ध्य हिमालयोः निवृज्जनपदो देशविषयौ तूपवर्तनम् त्रिष्वा गोष्ठान्नडप्राये नड्वान्नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे शाद्वलशादहरिते सजम्बाले तु पङ्किलः जलप्रायमनूपं स्यात् पुंसि कच्छस्तथाविधः स्त्रीशर्करा शर्करिलः शार्करः शर्करावति देश एवादिमावेवम् उन्नेयासिकतावति देशो नद्यम्बुवृष्ट्यम्बुसम्पन्नव्रीहिपालितः स्यान्नदीमातृको देवमातृकश्च यथाक्रमम् सुराग्निदेशे राजन्वान् स्यात्ततोऽन्यत्र राजवान् गोष्ठं गोस्थानकं तत्तु गौष्ठीनं भूतपूर्वकम् पर्यन्तभूः परिसरः सेतुरालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुन्नपुंसकम् अयनं वर्त्ममार्गाध्वपन्थानः पदवीसृतिः सरणिः पद्धतिः पद्या वर्तन्येकपदीति च अतिपन्थाः सुपन्थाश्च सत्पथश्चार्चिते ध्वनि व्यध्वो दुरध्वो विपथः कदध्वाकापथः समाः अपन्थास्त्वपथन्तुल्ये शृङ्गाटकचतुष्पथे प्रान्तरन्दूरशून्योऽध्वा कान्तारं वर्त्मदुर्गमम् गव्यूतिस्त्रीक्रोशयुगम् नल्वः किष्कुचतुश्शतम् घण्टापथः संसरणम् तत्पुरस्योपनिष्करम् द्यावा पृथिव्यौ रोदस्यौ द्यावा भूमी च रोदसी दिवस्पृथिव्यौ गञ्जातु रुमास्याल्लवणाकरः इति भूमिवर्गः. Okay, now whoever wishes to chant the Bhumi Vargaha from the beginning, please raise your hands.
Krishna Gudavalli Mahodaya. Krishna Gudavalli Mahodaya, can you please unmute? Krishna Gudavalli. Can you please unmute yourself, Mahodaya? राम राम Ram Ram Ram. अथ भूमिवर्गः भूर्भूमिरचलानन्ता रसा विश्वम्भरा स्थिरा धरा धरित्री धरणिः श्लोक्षो निर्ज्या काश्यपी क्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकुक् पृथ्वी क्ष्मावनिर् Bhagini. गोत्राकुर् पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गौहरी धात्री गौह्रीला कुम्भिनी क्षमा Vipula Gahvari Dhatri. विपुला गौहरी धात्री गौह्रीला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगति सागराम्बरा मृन्मृत्तिका प्रशस्ता तु मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादुषः क्षारमृत्तिका ऊषवानुषरो. Dhanyavadah. So each one can read 10 lines. Okay. Dhanyavadah. Adarsh. Thank you. Adarsh Tadwai. Can you please unmute? Adarsh Tadwai Mahodaya, can you please unmute? Adarsh Mahodaya. Astu, Sahana Bhagini. नमस्ते. Namaste. उषवानुषरोद्वाप्यन्यलिङ्गौ स्थलं स्थले. Dvavapyanya. Okay. उषवानुषरोद्. Oh, दीर्घम्. उषवानुषरोद्वावप्यन्यलिङ्गौ स्थलं स्थले. समानौ मरुधन्वानौ द्वेखिला प्रहते समे. त्रिष्वथो जगति लोकः विष्टपं भुवनं जगत्. लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः. देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः. Bhagini, Ekanimesham. Tatra, if you are going to stop at Prachya, Desha Pragdakshina Prachaha, that Visargaha has to be there if you are stopping there. देशः प्राग्दक्षिणः प्राच्यः उदीच्यः पश्चिमोत्तरः. प्रत्यन्तो म्लेच्छदेशस्यात् स्यात् मध्यदेशस्तु मध्यमः.
आर्यावर्तः पुण्यभूमिर्मध्यं विन्ध्य हिमालयोः निवृज्जनपदो देशविषयौ तूपवर्तनम् त्रिष्वा गोष्ठान्नडप्राये नड्वान्नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे। धन्यवादः। धन्यवादः धन्यवादः। अपराजिता भगिनी। महोदय। हाँ शाद्वलः। शाद्वलस्यादहरिते सजम्बाले तु पङ्किलः जलप्राये मनूपं स्यात् पुंसि गच्छस्तथा विद्धः त्रिशर्करा शर्करिलः शार्करशर्करावति देश एवादिमावेव मुन्नयासि कथावति देशो नद्यम्बुवृष्ट्यम्बुसम्पन्न व्रीहिपालितः स्यान्नदी मातृको देवमातृकश्च यथाक्रमम् सुराग्निदेशे राजन्वान् स्यात्ततोऽन्यत्र राजवान् गोष्ठं गोस्थानकं तत्तु गौष्ठीनं भूतपूर्वकम् पर्यन्तभूः परिसरः सेतुरालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुन्नपुंसकम्। धन्यवादः उत्तमम्। धन्यवादः। मिथिला भगिनी। Can those who have already recited lower your hands please? धन्यवादः। मिथिला भगिनी। अयनं वर्त्ममार्गाध्वपन्थानः पदवीसृतिः सरणिः पद्धतिः पद्यावत्तन्येकपदीति च अतिपन्थाः सुपन्थाश्च सत्पथश्चार्चिते ध्वनि व्यध्वो दुरध्वो विपथः कदध्वा कापथः समाः अपन्थास्त्वपथं तुल्ये शृङ्गाट्टकचतुष्पथे प्रान्तरं दूरशून्योध्वा कान्तारं वत्मदुर्गमम् गव्यूतिस्त्रीक्रोशयुगं नल्वः किष्कुचतुश्शतम् घण्टापथः संसरणं तत्पुरस्योपनिष्करम् द्यावा पृथिव्यौ रोदस्यौ द्यावा भूमि च रोदसी दिवस्पृथिव्यौ गञ्जातु रुमास्याल्लवणाकरः। उत्तमम्। पुनः आरम्भात्। कृष्णकुमारी मल्लवरपु भगिनी। नमस्कार। नमस्कारः। अथ भूमिवर्गः भूर्भूमिरचलानन्ता रसा विश्वम्भरा स्थिरा धरा धरित्री धरणिः क्षूणिर्ज्याकाश्यपी क्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राः कुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गः
वरीधात्री गौरिला कुम्भिनी क्षमा भूतदात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादुषक्षारमृत्तिका तत्र उ- स्यादूषः क्षारमृत्तिका स्यादुषः क्षारमृत्तिका धन्यवादः भगिनी धन्यवादः मोहिनी भगिनी I am very slow. no problem this is a practice session so Okay. Ushavan usharodva dvavapyanyalingo sthalam sthalim samano marudhandvano dve marudhandvano dve khila prahate samem trishvayo जगति त्रिष्वथो जगति लोकः विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः देशः दक्षिणः प्राच्य उदिच्यः there is a visarga pratyah when we are stopping at prachya then we have to add the visarga. If we are reciting continuously, then the visarga will not be there. I did not notice visarga sandhi rule. Pratyah udichyah pachimottarah pratyanto mlecha deshasyan स्यात् मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिः पुण्यभूमिः मध्यम विंध्य हिमालयोः निवृज्जनपदो देशः there you can't stop. Nivrjanapado desha vishayau. Okay. निवृज्जनपदो देशविषयो तु प्रवर्तनम् विषयौ तु प्रवर्तनम् त्रिष्वागोष्ठान् नडप्राये नड्वल इत्यपि कुमुदप्राये कुमुदप्राये वेतस्वान् बहुवेतसे धन्यवादः धन्यवादः
Anne Bhagini. Namaste. Where are we? Kumuda. Okay. Shadvala Shadharite Sajambale tu Pankilah Jalaprayamanupam Syat Pumsi Kachhastatha Vidhah Stri Sharkara Sharkarilah Sharkara Sharkaravati देश एवादिमावेव मुन्नेया सिकतावती देशो नद्यम्बुवृष्ट्यं भूसम्प्रपन्नव्री Sampanna. सम्पन्नव्रीहिपालितः स्यन्नदी मातृको देवमातृकश्च यथाक्रमम् Syannadi. स्यान्नदी मातृको देवमातृ oh, we jumped Oh, sorry. Okay. स्यान्नदी मातृको देवमातृकश्च यथाक्रमम् सुराग्नि देशे राजन्वान् स्यात्ततोऽन्यत्र राजवान् गोष्ठन् गोष्ठानकं तत्तु गौष्ठिनं भूतपूर्वकम् पर्यन्तभूः परिसरः सेतुराल्लौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुन्नपुंसकम् धन्यवादः. धन्यवादः. Muttulakshmi Bhagini. Muttulakshmi Bhagini, can you please unmute? सरणी पद्धति पद्या वर्तन्येकपतीति च अतिपन्थासु पन्थाश्च सत्पथश्चर्तिते ध्वनि सत्पथश्चार्चिते ध्वनि. सत्पथश्चार्तिते ध्वनि यद्धो दुरद्धो विपथः कदध्वा का पथः समाः अपन्थास्त्वत्पथन्तुल्ये शृङ्गाटकचतुष्पथे प्रान्तरं दूरशून्योद्ध्वा कान्तारं वर्त्मदुर्गमम् दुर्गमं गव्यूतिस्त्री क्रोशयुगं नल्वः किष्कुचतुश्शतम् घण्टापथः संसरणं तत्पुरस्योपनिष्करम् द्यावा पृथिव्यौ रोदस्यौ द्यावा भूमि च रोदसी द्यावा भूमि च रोदसी. द्यावा भूमि च रोदसी दिवस् पृथिव्यौ गञ्जातु रुमास्याल्लवणाकरः इति भूमिवर्गः. धन्यवादः. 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 विशालाक्षी रमणी भगिनी. नमस्ते भगिनी. नमस्ते. अधः भूमिवर्गः भूर्भूमिरजलानन्दा रसा विश्वम्बरा स्थिरा धराधरित्री धरणिः
क्षोणिर्द्याकाश्यपीक्षितिः सर्वं सहा वसुमती वसुदोर्वी वसुन्धरा होत्राकुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी दात्री गौरिला कुम्भिनी क्षमा भूतदात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्तातु मृत्सा मृत्स्ना च मृत्तिका उर्वरा मृत्सा मृत्स्ना च मृत्तिका मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या साधूषः क्षारमृत्तिका ऊषवानुषरोध्वाप्यन्यलिङ्गौ स्थलं स्थली 10 lines. So okay maybe next time. Okay, thank you. धन्यवादः. आदर्श महोदय. नमस्ते भगिनी. नमस्ते. ऊषवानुषरोध्वावप्यन् प्रारम्भं करोमि. आमामामाम्. ऊषवानुषरोध्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वेखिला प्रहते समे त्रिष्वथो जगति लोको विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः देशः प्राक् दक्षिणः प्राच्यः उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छदेशस्याद् मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिः मध्यं विन्ध्यहिमालयोः निवृज्जनपदो देशविषयौ तूपवर्तनम् त्रिष्वा गोष्ठान्नडप्राये नड्वान्नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे. धन्यवादः. उत्तमम्. Those who have recited, if you can please put your hands down, it will be easier for me. Tripura Sundari Ramamurthy Bhagini. हरि ओम महोदय, श्रूयते वा? हरि ओम. श्रूयते. कुत्रतः? अत्र कुमुद्वान् न शाद्वलक्षाद्धरिते जम्भवाले तु पङ्किलः शाद्वलक्षादहरिते तजम्भाले तु पङ्किलः जलप्रायमनूपं स्यात् पुंसि कश्चित्तथाविदः स्त्री शर्करा शर्करिलः शर्करावती देश एवादिमावेवम् उन्नेयासि कथावती देशो नद्यम्भु वृष्ट्यं देशो नद्यम्भु वृष्ट्यम्भुः सम्पन्न व्रीहिपालितः स्यान्नधमातृको देवा स्यान्नधीमातृको देव मातृकश्च यथाक्रमम् सुराज्ञी देश
राजन्वान् स्यात् तत्तोऽन्यत्र राजवान् गोष्ठं गोस्थानकं तत्तु गौष्ठिनं भूतपूर्वकं पर्यन्त गौष्ठीनं भूतपूर्वकं पर्यन्त भूः परिसरः सेतुरालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुंसकम्। धन्यवादाः भगिनी। धन्यवादः महोदय। स्वाति संगीतराव भगिनी। स्वाति भगिनी, can you please unmute and read from Ayanam? नमस्कारः भगिनी। नमस्कारः। पठतु। अयनं वर्त्ममार्गाद्वा पन्थानः पदवीसृतिः सरणिः पद्धतिः पद्या वर्तन्येकपदीति च अतिपन्थाः सुपन्थाश्च सत्पन्थश्चाचिते ध्वनि व्यध्वो दुरध्वो दुरथः विपथः ततद्वा कापथः समाः अपन्थास्त्वत्पथं तुल्ये शृङ्गाटकचतुष्पथे प्रान्तरं दूरशून्योऽध्वा कान्तारं वर्त्मदुर्गमं गव्यूतिस्त्रीक्रोशयुगं नल्वः किष्कुचतुश्शतम् घण्टापथः संसरणं तत्पुरस्योपनिष्करम् द्यावा पृथिव्यो रोदस्यौ द्यावा भूमि च रोदसी द्यावा पृथिव्यौ द्यावा पृथिव्यौ रोदस्यौ द्यावा भूमि च रोदसी दिवस पृथिव्यौ गञ्जातु रुमास्याल्लवणाकरः। उत्तमम् उत्तमम्। Great. लक्ष्मी भगिनी। भूमिरचलानन्ता रसा विश्वम्भरा स्थिरा। Is this Lakshmi Bhagini? नमस्ते भगिनी। नमस्ते। भूर्भूमिरचलानन्दा रसा विश्वम्भरा स्थिरा धरा धरित्री धरणिः शोणिज्याकाशवीक्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मयी त्रिपुला गह्वरी धात्री गौरिला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादुषः क्षारमृत्तिका। उत्तमं, धन्यवादः। धन्यवादः। चित्रा श्रीकांत भगिनी। नमस्ते भगिनी। नमस्ते।
ऊषवानुषरोद्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वेखिला प्रहते समे त्रिष्वतो जगति लोको विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वदेः देशः प्राग्दक्षिणः प्राच्यः उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छ देशः स्यात् मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिः मध्यं विन्ध्य हिमालयोः निवृज्जनपदो देशविषयौ तूपवर्तनम् त्रिष्वा गोष्ठान्नडप्राये नड्वान् नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे। धन्यवादः। धन्यवादः भगिनी। धन्यवादः। Ask 5, ASK 5. From 21. शाद्वलशादहरिते सजम्बाले तु पङ्किलः जलप्रायमनूपं स्यात् पुंसि कच्चस्तथाविधः स्त्रीशर्करा शर्करिलः शार्करः शर्करावती देश एवादिमावेव मुन्नेय सिकतावती देशो नद्यम्बुवृष्ट्यम्बु सम्पन्नव्रीहिपालितः स्यान्नदी मातृको देवमातृकश्च यथाक्रमं सुरग्निदेशे सुराग्निदेशे राजन्मान् स्यात् तत्स्यात्ततोऽन्यत्र राजवान् गोष्ठं गोस्थानकं तत्तु गौष्ठीनं भूतपूर्वकं पर्यन्तभूः परिसरः सेतुरालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुन्नपुंसकं। धन्यवादः। धन्यवादः। भरणीश्वरी। नमस्ते मैम। नमस्ते। अयनं वर्तम मार्गात्व पन्थानः पदवीं श्रुतिः पदवी श्रुतिः सरणिः पद्धतिः पत्य वर्तन्येकपदी च दीति च अधिपन्था सुपन्थाक्ष सत्पत्यक्षर्चिते ध्वनि सत्पथश्चार्चिते ध्वनि तत्पदश्चार्चिते ध्वनि व्यद्वो धुरद्वो विपत्तः कदत्वा कापतः समाह अपन्तास्त्वपत्तं तुल्ये शृङ्गाटक चतुष्पते प्रान्धरं दूरशून्योद्वा दूरशून्योद्वा प्रान्धरं दूरशून्योद्वा कान्तारं वर्त्मदुर्गमं गव्यूधिस्त्री क्रोशयुगं नल्वः किष्कुस्तुस्तकम् नल्वः किष्कुचतुश्शतम् नल्व किष्कुच्छुतकम् चतुश्शतम् कुश्चतुश्शतकम् घटापदः
घण्टापदः संसरणं तत्पुरस्योपनिष्करम् द्वापा पृथिव्यौ रोतस्यौ द्यावा पृथिव्यौ द्यावा द्यावा पृथिव्यौ रोदस्यौ द्यावा भूमि च रोदसी दिवस्पृथिव्यौ गच्छातु रुमा स्याल्लवनाकरः इति। धन्यवादः। धन्यवादः। मुझे लगा शायद उन्हें पेन चाहिए, इसलिए उनसे पूछा तो वो बोले बीमारी के कारण मेरे हाथ कांप रहे हैं और मुझे पैसे निकालने की स्लिप भरनी है। शिशिर शान भोग महोदय। नमस्ते। नमस्ते। अथ भूमिवर्गः भूर्भूमिरचलानन्ता रसा विश्वम्भरा स्थिरा धरा धरित्री धरणिः क्षोणिर्ज्याकाश्यपि क्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्र कुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौरिला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता तो मृत्सा मृत्स्ना च मृत्तिका उर्वरा मृत्सा मृत्स्ना च मृत्तिका मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादूषक्षार मृत्तिका स्यादूषः क्षार मृत्तिका स्यादूषः क्षार मृत्तिका। धन्यवादः। धन्यवाद। सीतारामन महोदय। नमो नमः। नमस्ते। ऊषवानुषरोत्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वे स्खिला प्रहते समे त्रिष्वथो जगति लोकः विष्टपं भुवनं जगत् लोकोऽयं भारतौ वर्षं शरावत्यास्तु योऽवधेः देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छदेशः स्यात् मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिः मध्यं विन्ध्यहिमालयोः निवृज्जनपदो देशविषयौ तूपवर्तनम् त्रिष्वा गोष्ठान्नडप्राये नड्वान्नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेदस्वान् बहुवेतसे। धन्यवादः। शर्वरी भगिनी, शर्वरी भट्ट। भगिनी शृणोति वा? हाँ, श्रूयते। भगिनी शाद्वल शाद्वल हरिते सजम्बाले तु पंकिलः जलप्रायमनूपं स्यात् पुंसि भगिनी कच्छस्तथा विधः पुंसि कच्छस्तथा विधः स्त्री शर्करा शर्करिलः
शार्करः शर्करावती देश एवादिमावेव मुन्नेयो एकनिमेषं तत्र देश एवादिमावेवम् अनन्तरं देश एवादिमावेवम् सिकता इव सिकतावती देशो नद्यम्बु वृष्ट्यम्बु देशो नद्यम्बु वृष्ट्यम्बु वृष्ट्यम्बु सम्पन्नव्रीहिपालितः स्यान्नदी मातृको देव मातृकश्च यथा क्रमम् सुराग्निदेशे राजन्वान् स्योत्ततोऽन्यत्र राजवान् भगिनी स्यात्ततोऽन्यत्र राजवान् गोष्ठं गोस्थानकन्तत्तु गौष्ठीनं भूतपूर्वकम् पर्यान्तभूपरिसरः सेतुरालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुन्नपुंसकम् धन्यवादः अमृतवल्ली नमस्ते भगिनी नमस्ते अयनं वर्त्ममाघाज्य सन्तानपदवीसृतिः सरणीकर्तवीपद्य वर्तन्वेकपरीति च अतिपन्तासु पन्ताच्च तत्प्रतच्चार्चिते ध्वनि व्यध्वो दुरध्वो विपत ततद्वासापतसमाह अपन्तास्त्वपतं तुल्ये शृङ्गाटकचतुष्पते क्रान्तरन्दूरशून्योद्वा कान्तारं वर्त्मदुर्गमम् गव्यूतिस्त्रीक्रोशयुगम् नैरकिष्टुचतुष्शतम् कन्तापतसंस्मरणम् तत्पुरस्योपनिष्करम् यावा पृथिव्यौ रोदस्यौ यावा भूमि च रोदसी दिवस्पृथिव्यो गञ्जातु भूमास्यालवनाकरः इति भूमिवर्गः धन्यवादः धन्यवादः So we will stop here today. Any questions? When the group is open, you can post there. Okay. Swasti prajabhyah paripalayantam nyayena margena mahim mahishaah
गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु